ॐ श्री गणेशाय नमः। ॐ श्री परमात्मने नमः। अथ श्री विष्णुसहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभासत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो वयः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्थाणुर्भूतादिनिधिरव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्कराख्यो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभो। विश्वकर्मा मनुस्त्वष्टा स्थविष्टः स्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताख्यः प्रतर्दनः। प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधरसः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिर्मेयात्मा सर्वयोगविनिःसृतः। वसुर्वसुमना सत्यः समात्मा सम्मितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुरुष्योनिः शुचिस्रवाः। अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः। वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदविद्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्नष्टः चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वेद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देशिवपुः श्रीमान् अमेयात्मा महादृधृक्। महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्त्रा विश्रुतात्मा सुरारिः। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधिः। अग्रणी ग्रामिणीः श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अहः संवर्तको वह्नि अनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः। सत्कृता सत्कृतः साधुर्जह्नु नारायणो नरः। असंख्येयो प्रमेयात्मा विशिष्टः सृष्टिकिच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः स्तुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः सिपिविष्टः प्रकाशनः। ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः। ऋद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशुद्भवो भानुः शशिबिन्दुः सुरेश्वरः। औषधं जगतः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामकृतकान्तः कामः कामप्रदः प्रभुः। युगादिकृत युगावर्तो नैकमायो महासनः। अदृश्यो व्यक्तिरूपश्च सहस्रजितनन्तजित्। इष्टो विशिष्टः शिष्येष्टः शिखिण्डी नहसो वृषः। क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधरः। अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः। अपां निधिरधिष्ठानः अप्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्धरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। अशोकस्तारणः तारः शूरः शौर्यजनेश्वरः। अनुकूलः सदावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृत्। महर्दृद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः सर्वो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवान् मितासनः। उद्भवः चोवणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः सस्थानः स्थानदो ध्रुवः। परर्धि परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्दौक्षजः। ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्थाणु प्रमाणं बीजमव्ययम्। अर्थो अनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्तुविष्टो भूद्धर्मयोपो महामखः। नक्षत्रनेमी नक्षत्री क्षमः क्षामः समीहनः। यज्ञेज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापनः स्ववसो व्यापी नैकात्मा नैककर्मकृत्। वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मकृद्धर्मी सदसदक्षरमक्षरम्। अविज्ञाता सहस्रांशु विधाता कृतलक्षणः। गभस्तनेमी सत्तस्तु सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः। सोमपोऽमृद्वपुः सोमः पुरुजित् पुरुषोत्तमः। विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः। जीवो विनियता साक्षी मुकुन्दो मितविक्रमः। अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः। अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशा दक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेदा स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधन्वाखण्ड परशुर्दारुणो द्रविणप्रदः। दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरो निजः। त्रिसामा सामगः साम निर्वाणं भेषजं विकक्। सन्न्यासः कृच्छमः शान्तो निष्ठा शान्तिपरायणः। शुभाङ्गः शान्तिदः सृष्टा कुमुदः कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाख्यो वृषप्रियः। अनिर्वर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः। श्रीवत्सवक्ष्या श्रीवास श्रीपति श्रीमताम्बरः। श्रीदः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकात्र्याश्रयः। स्वक्षः स्वङ्गो सतानन्दो नन्दिर्ज्योतिगणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः। उदीर्णः सर्वतश्चक्षु अनीशः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मान् अर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नो मितिविक्रमः। कालनेमिनिहा वीरः शौरिः शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिर्देश शिवपुरविष्णु वीरो अनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद् ब्रह्म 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 विवर्धनः। ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाकर्मो महाकर्मा महातेजा महोरगः। महाकर्तुर्महायज्वा महायज्ञो महाहविः। स्तव्यः स्तवप्रियः स्तोत्रं स्तुति स्तोतारणप्रियः। पूर्णा पूर्यता पुण्यः पुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमना हविः। सद्गति सत्कृति सत्ता सद्भूति सत्परायणः। सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासु निलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोधा पराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान्। अनेकमूर्तिरव्यक्तः सतमूर्तिः सताननः। एकोनेकः सवः कः किं यत्तत्पद्मनुमुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे। वीरः विषमः शून्यो धृता शिरश्चलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक्। सुमेधा मेधजो धन्यो सत्यमेधाधराधरः। तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नैगशृङ्गो गदाग्रजः। चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजये। सुवर्णविन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाहृदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यो पावनो निलः। अमृतासु अमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुवृतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधो दुम्बरो अश्वच्चाणूरान्द्रीनिषूदनः। सहस्रार्ति सप्तजिह्वा सप्तेदा सप्तवाहनः। अमूर्तिरनघोचिन्त्यो भयकृत भयनाशनः। अणुर्बृहत्कृशः स्थूलो गुणभिन्निर्गुणो महान्। अधृतः स्वधृतः स्वास्य प्रागवंशो वंशवर्धनः। भारभृत् कथितो योगी योगी सह सर्वकामदः। आश्रमः श्रमणः श्यामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियार्होर्हः प्रियकृतिप्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुत भुग्विभुः। रविर्विरोचनः सूर्यः सवितारविलोचनः। अनन्तो हुद्भुगभोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सना सनातनतमः कपिलः कपिरप्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति भुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः। शब्दातिगः शब्दसः शिशिरः सर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः शमिणाम्बरः। विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपो अनन्तश्रीजितमन्युर्भयापहः। चतुरस्रो गभीरात्मा विदिशो व्याधिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जन जन्मादिर्भीमो भीम पराक्रमः। आधारनिलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः। प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः। भूर्भुवस्त्वरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद् यज्ञकृद् यज्ञे यज्ञभुग् यज्ञसाधनः। यज्ञान्तकृत् यज्ञगुह्यम् अन्नमन्नादयेव च। आत्मयोनि स्वयं जातो वैखानः सामगायनः। देवकीनन्दनः श्रेष्ठा क्षितीशः पापनाशनः। शङ्खवृन्दन्दकी चक्री सारङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुध सर्वप्रहरणायुध। ॐ नमः इति।